काष्टकम् कलद्रक्तमुण्डावलीकण्ठमाला महोघोर रावासुदंष्ट्राकराल विवस्त्रा मुक्तकेशी महाकालकामाकुलकालिकेयम् भुजे वामयुग्मे शिरोसिं दधान वरं दक्षयुग्मे भयं वै तथैव सुमध्यापि तुङ्गस्तना भारनम्रालसद्रक्त सुकृद्वया सुस्मितस्य शवद्वन्द्वकर्णावतंसा सुचेशी लसत्प्रेषमपाणिं प्रयुक्तैककाञ्ची शवाकारमञ्चाधिरूढा शिवाभिः चतुर्दिक्षु शब्दायमानाभिरेजे वीरञ्चादिदेवास्त्रयस्ते गुणास्त्रीन् समाराध्य कालीं प्रधाना बभूवुः अनादिं सुरादिं मकादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवाः जगन्मोहनीयं तु वाग्वादनीयं सुहृत्पोषिणी शत्रुसंहारिणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं विन्दन्ति देवाः इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थं प्रकुर्यात् तथा से कुतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विन्दन्ति देवाः सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवत्ते जपध्यानपूजा सुधादौत पङ्कस्वरूपं त्वदीयं न विन्दन्ति देवाः चिदानन्दकन्दं हसन्मन्दमन्दं शरश्चन्द्रकोटिप्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विन्दन्ति देवाः महामेघकाली सुरक्तापि शुभ्रा कदाचिच्चिद विचित्रा कृतियोगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देवाः क्षमस्वापराधं गुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभाराभावात् स्वरूपं त्वदीयं न विन्दन्ति देवाः यदि ध्यानयुक्तं पठेत्यो मनुष्यः तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्वृते चापि मुक्तः स्वरूपं त्वदीयं न विन्दन्ति देवाः इति श्रीमच्छङ्कराचार्यकृत
श्रीकालिकाष्टकं सम्पूर्णं सन्मङ्गलानि भवन्तु।